स्विन्द्रः अग्निरागर्भं दशरे विरोधा स्थान आवश्यग्रस्यो न भवन्तो या सागं राजा वरुणो जातिमध्ये सत्यानृते अवपश्यन् जनानाम् अधश्च दश्चजोजाः पावकास्थान आवश्यग्रस्यो न भवन्तो या सा आन् देवादिविकृण्वन्ति भक्षैरा अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं वजसोऽन्दन्ति शुक्रास्तान आपश्यग्रस्यो न भवन्तो कृपेन माटक्षुषावश्यका वश्यपजा तुनवोपस्पृशदत्वजं मे सर्वागम् अग्नेगं रप्सुषदो हवे वोमनिवर्चो बलभोजो निधत्ता यदस् सम्प्रजटीरहावनदता हते तस्मादानद्यो नामस्थता वो नामानि सिन्धवः वरुणेन दाश्रीभगं समवल्गदा ोरिन्द्रो बोधितेस्तस्मादापो अनुष्ठन अपकामग्रस्यन्दमाना अविवरदबोहितम् इन्द्रोपशक्तिभिर्देवीस्तस्माद्वार्नाम बोहितम् एको देवो अप्यतिष्ठच्छन्दमानादिशापशम् उदानि शर्महेरिति तस्मादुदगमुच्यते आपो भद्राघृतमिदाप आसुरग्नेशो मो बिभ्रत्या परित्ताः तीव्रानुसो मध्यप्रचामरङ्गम आमा आप्राणेन सह वर्तुसगन् आदित्पश्याम् गच्छति वाङ्न आसाम् मन्ये भेदानो अमृतस्य दधि हिरण्यवर्ण अद्रुमैङ्गदावः आपोहिष्ठामजभवस्तान ऊर्जेन धातन महेरणादिचक्षुषे उषदीरिव मादरः तस्मा अरङ्गमामवोडस्य क्षजारजिन्वथा आपो जनगथाजनः दिविश्रयस्वान्तरिक्षेरदस्व पृथिव्या ब्रह्मवर्चसमसि ब्रह्मवर्चसायत्वा अपाङ्ग्रहा स्वसमेदुदे विश्वदस्वमवृष्णिरम् भवावादस्य सङ्गथे आप्यायस्वमदिन्दमसो भविश्वाभिरोतिभिः भवानः सप्रथस्तमः सन्ते पजागुंसि समुजन्तवादाः संवृष्टिराण्यभिमातिशाह आप्याजमानो अमृताय स्वमदिविश्रभागस्युत्तमानुधिष्वा सद्यो जातम् प्रपद्यापि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भव स्वमाम् भवोद्भवाय नमः दधिक्रावुण्णो अकारिषन् जिष्णोरश्वस्य वादिनः सुरभिरामुखाकरतृण आयोगं शितारिषत् आदधिक्राश्वसा पञ्चकृष्टे सूर्यदिव ज्योतिषावस्तदाना सहस्रसाश्च दशा वाज्यर्वा पृणक्त्वमध्वास विमावचागुंसि देवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो करणाय नमो बलाय नमो बलप्रमथनाय नमः सद्भूतनमनाय नमो मनोन्मनाय नमः Gracias.
ज्योतिरसिते ज्योतिरेको वस्वितात् पुनात्वच्छेद्रेण पवित्रेण वसः सूर्यस्य रश्मिभिः घृतम् मिमिक्षिरे घृतमस्य यो निर्घृते श्रुतो घृतमवस्य धामा अनश्वधमावहमादजस्व स्वाहा कृतम् वृषभवक्षिहव्यम् अघोरे एभ्यो च घोरे एभ्यो घोर घोरधरेभ्यः सर्वे एभ्यः सर्व सर्वे एभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः माध्वीर्ण सन्तोषधीः मधुरक्तमुतोषसि मधुमत्पार्थिवगं रजः मधुद्यौरस्तु नः पिता मधुमान्न वनस्पतिर्मधुमागम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः यन्मधुनो मधव्यं परभवन्नाद्यं वीर्यम् तेनाहं मधुना मधव्येन परवेणान्न वीर्येण परवान्नाद मधव्यासानि तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तानः शिवाः शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भोदमृतम् प्रजासो तच्छम्भरन्नुत्तरतो निधाय अधिप्रगच्छन्तु निचिन्तरेण स्वादुः पवस्व दिव्याय जन्मने स्वादुरिन्द्राय स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमाम् अदाभ्यः ईशानः सर्वविद्यानामीश्वरः सर्व सदाशिवम् याः फलिनीर्या अफला अपुष्पायाश्च पुष्पिणीः बृहस्पति प्रसोदास्तानो मञ्चन्वगुंहसः अपैतमृत्युरमृतम् न आगन्वैव स्वतो न अभयम् कृणोतु पर्णम् वनस्पतेरिवाभिनश्चीरदागुम् सजदान्नश्च चैपतिः परम् मृत्यो अनुपरे हि पन्थ यस्ते स्व इतरो देवजानात् चक्षुष्मदे शृण्वते दे ब्रवीभिमानः प्रजा वीरिषो बोध वीरान् वादम् प्राणम् मनसान् वारभामहे प्रजापतीयो भुवनस्य गोपाः ीमहे अमूत्रभोजा दधयद्यमस्य बृहस्पते अभिषस्ते रमुञ्जः प्रत्यौहतामश्विना मृत्यमस्माद्देवानामग्नेभिषजाषजेभिः हरिगुम् हरन्तमनुजन्ति देवा विश्वस्येषानम् ब्रह्मदीनाम् ब्रह्म सरोपमनुमेदमागादजनम् मा विवधेर्विक्रमस्व शल्कैरग्निमिन्धान उभौ लोकौ सनेमहम् उभयोर्लोकयोरुध्वाज मृत्युन्तराम्यहम् मा छिदो मृत्यो मावधीर्मा मे बलम् विवृहो मा प्रमोषीः प्रजाम् हविषा विधेमा मानो महान्तमुदमानो अर्भगम् मानवुक्षन्तमुदमानवुक्षितम् मानोपधे पितरम् मोदमातरम् मानस्तनवो रुद्ररीरिषः मानस्तो केतनदे मान आजुषि मानो अश्वेषुरीरिषः वीरान् मानो रुद्रभामिदावधीर मत्वदेतान्यन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहमस्तन्नो अस्तु वयज्ञस्यामवदजोरदीणा सुस्थिरा विषस्पतिर्वृत्रः विमृधो वशी वृषेन्द्रः पुर एतुनः स्वस्थिरा अभयङ्करः त्र्यम्बकैरजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षैरमामृतात् अपमृत्युमपक्षुधम् अपेतः शपथञ्जहि अधानो अग्न आवह राजस्पोषकम् सहस्रिणम् एते सहस्रमजुतम् पाशाः मृत्योमर्त्यार्यहन्तवे तानुरिज्ञस्य मारजा सर्वानवरजामहे मृत्यवे स्वाहा स्वाहा भोर्भवस्वः वोजो बलम् ब्रह्मक्षत्रम्
Yesha Mahata Satyam Dapa Nama Rupam Amrutam Chattha Shratram Mana Ayoha Vishvain Yesha Mahaha Samandapa Harubhaha Yadave Dada Diva Bavakosi Vishvanara Diva Vaidyutasi Shambraja Bhyade Jamana Yalokam Urjam Pushtinda Dadabhyava Vritsva Dharshan Nityavushtangarishani Ishvarikum Sarvabhutanam Kamihabakvade Shridam Upaasmi Gajatana Raspavamana Dendave Abhidevam Idakshate Ajanete Parajane Durva Arohantu Pushpini Pradashta Pundari Gadi Samudrasya Graha Ime Tatsuvarna Gamhiranyam Bhavad Tatsuvarnasya Hiranyasya Janma Evagum Suvarnasya Hiranyasya Janma Veda Suvarna Atmana Bhavati Tatsayoravranimahe Gadun Yajnada Gadun Yajnabadade Vivi is Swastirastunaha Swastir Manushebhyah Vormandiyatude Sajam Shanna Astudvivade Sanjadushpade Om Shanti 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 Asha aste dinga jamano so adurasha aste suprajastva masha aste sajada vanasya masha aste tarande vajadya masha aste bhoja haviskarana masha aste divyandha masha aste vishvam prija masha aste
किदनेन हविषाशास्ते तदस्यात्तद्रुध्याद तदस्मै देवारासन्ताम् तदग्निर्देवो देवेभ्यो वनते वयमग्निर्मानुषाः इष्टं च वेदं च उभेचनोद्यावा पृथिवी अगुम्हसस्पादा इह गतिर्वामस्येदं च नमो देवेभ्यः ఆపాదాళనభస్థళాంతభువన బ్రహ్మాండమా విస్ఫురజ్యోతిస్ఫాటికలింగమౌలి విలసత్పూర్ణేందమాందామృతైః హస్తోకాప్లుతమేకమీషమనిషం రుద్రానువాకాంజపంధ్యాదేదీప్సితసిద్ధరేత్రపదం విప్రాభిషించేచ్ఛివం బ్రహ్మాండౌ వ్యాప్తదేహాభసిదహి మరుచాభాసమానా భుజంగైః కంఠే కాల కబర్దాః కలతు శశికళాశ్చండకోదండహస్తాః త్రక్షారుద్రాక్షభూషాః ప్రణతభజహరాః శాంభవా మూర్తిభేదా రుద్రాశ్రీ ప్రకటిత విభవానః ప్రగచ్చంత సౌఖ్యం షంచ మే మజశ్చ మే ప్రియంచ మేను కామశ్చ మే కామశ్చ మే సౌమనసశ్చ మే తమే శ్రేయశ్చ మే వశ్యశ్చ మే గషశ్చ మే భగశ్చ మే ద్రవిణం చ మే ధర్తా చ మే క్షేమశ్చ మే ధృతిశ్చ మే విశ్వం చ మే మహశ్చ మే జ్ఞాత్రం చ మే సోశ్చ మే ప్రసోశ్చ మే శీరం చ మే లజశ్చ మరుదం చ మే మృతం చ మే యక్ష్మం చ మే నామరత్ జీవాతుష్ట మే దీర్ఘారుత్వం చ మే నమిత్రం చ మే భరం చ మే సుగం చ మే శకనం చ మే సుదినం చ మే ఇడా దేవోర్మనుర్యజ్ఞనేర్బృహస్పతిరుక్తామదారిషగుంసిషద్విశ్వే దేవాస్సోక్తవాదః పృథివిమ మామాహిగుంసైర్మధుమనిష్యే మధుభక్ష్యాపి మధుమదిష్యాపి మధుమతీన్ దేవేభ్యో వాచముద్యాసుకుం శుశ్రూషేణ్ మనుష్యేభ్యస్తం మా దేవా అవందుషో భారీ పితరో నమజంతు ఓం శాంతి శాంతి శాంతిః శంభవే నమః ఓం నమో భగవతే రుద్రాయ ఓం నమస్తే రుద్రమన్యవ ఉదోద ఇషవే నమః యాదగిషు శివతమా శివం బభోవతే ధను శివాశరవ్యాజాతపదానో రుద్రమృడజ యాతే రుద్రశివాతనోరఘోరావాపకాశిని ప్రజానస్తనుభాషంతమజా గిరిషంతాభిజాగశైః యా విషుం గిరిషంత హస్తే విభర్షస్తవే శివాంగిరిత్రదాంగురుమాహిగుంసేః పురుషం జగత్ శివేన వనసా త్వా గిరిషాచ్ఛావజామసి యథా నః సర్వమిజ్జగదక్ష్మగుం సమనా అసత్ అధ్యవోచనధి వక్తా ప్రథమో దేవ్యాభిషగ అహేకస్తు సర్వాన్ జంభరన్ సర్వాశ్చ జాతు ధాన్యః అసౌ యస్తామ్రో అరుణ ఉత బభ్రస్వ మంగళః ఏ చేమాగుం రుద్ర అభిజో దిక్షుశ్చితాః సహస్రశో వై భేడ ఈమహే అసౌవ్యోప సర్పజ నీలగ్రీవో విలోహితః ఉదయనం గోప అదృషన్ అదృషన్ నృహార్యః ఉదయనం విశ్వా భూతాని సుదృష్టో మృణజాతినః నమో అస్తు నీలగ్రీవాన సహస్రాక్షాజ మీషుషే అథోరే అస్సు ధత్వానో హంతేభ్యో కరం నమః ప్రపంచ ధన్వనస్తు ముభయోరార్తిరోర్జ్యాం యాశ్చ దేహస్త గిషవః పరాతా భగవో వప అవజత్ ధనస్త్వగం సహస్రాక్షతే సుధే ఋషీర్ఘశల్యానాం ముఖాశివో నః సువనా భవ విద్యం ధనః కవర్తినో విశల్యో బాణవాగుం ఉద అనేషం నస్యేషవ ఆభురస్స నిషంగసిః యాతే హేతుర్మేఢుష్టమహస్తే బభూవతే ధనుః తయాస్మాన్ విశ్వదస్తుమక్ష్మయా పరిభుజ నమస్తే అస్వాజుధారానాదార దృష్టవే ఉభాభ్యాముదతే నమో బాహుభ్యాంతవధన్వనే పరిదే ధన్వనో హేతుదస్మాన్ వృణక్ విశ్వదః అథోజ ఇషుధిస్తవారే అస్మన్నిధే హితం నమస్తే అస్తు భగవన్ విశ్వేశ్వరాజ మహాదేవాయ త్రిపురాంతకాయత్రికాలాగ్నికాలాగ్నికాలాగ్నిరుద్రాజ మృత్యుంజరాజ సర్వేశ్వరాజ సదాశివాజ శ్రీమన్మహాదేవాజ నమః నమో హిరణ్యబాహవే సేనాన్యే దిశాం చ పతదే నమో వృక్షేభ్యో హరికేషేభ్యః పశూనాం క్షేమదే పథీనాం పతదే నమో నమో బభ్రషాద వివ్యాధినేన్నానాం పతదే
हरिकेशाय पवित्रे पुष्टानां पुतले नमो नमो भवस्तहेत्ति जगदाम् नमो रुद्राय ददाविने क्षेत्राणां पुतले नमो नमः सूताय हन्त्यानां पुतले नमो नमो रोहिताय स्थपतले पुतले नमो नमो मन्त्रिणे पाटिचार्य कक्षाणां पुतले नमो नमो भवन्तने वारिवस्कृतार्यौषधीनां नमो नम उच्चैर्घोषाय क्रन्दनदे भक्तीनां पुतले नमः कृत्स्नवेदाय धावते सत्त्वनां पुतले नमः नमः सहमानाय दिव्याधिन आव्याधिनीनां नमः कुकुभाटनिषङ्गिणेस्तेनानां पुतले नमो गिणगिषुधिमते तस्कराणां पुतले नमो नमो वञ्चते परिवञ्चते स्थायूनां पुतले नमो मुष्टदां पुतले नमो नमो नम वृष्णीषिणे गिरिचरादकुलुञ्चानां पतदे नमो नम इषुमद्भ्यो धन्वाविभ्यष्टवो नमो नम आदन्वाने प्रतिदधानेभ्यष्टवो नमो नम आदच्छद्भ्यो विसृजद्भ्यष्टवो नमो सेभ्यो विद्यद्भ्यष्टवो नमो नम आसीनेभ्यश्चानेभ्यष्टवो नमो जाग्रद्भ्यष्टवो नमो नमस्तिष्ठद्भ्यो धावद्भ्यष्टवो नमो नमः सभा स्वभावदिभ्यष्टवो नमो नमो अश्वे स्वपदिभ्यष्टवो नमः ेभ्यश्चवो नमो मुगणाभ्यस्त्रिगुम्हतेभ्यश्चवो नमो नमो वृच्छे वृच्छपदिभ्यश्चवो नमो नमो व्रातेभ्यो नमो नमो गणेभ्यो गणपदिभ्यश्चवो नमो नमो विरूपे विश्वरूपेभ्यश्चवो नमो महत्क्षुल्लकेभ्यश्चवो नमो नमो रथेभ्यो रथेभ्यश्चवो नमो रथेभ्यो रथपदिभ्यश्चवो नमो सेनाभ्यस्सेनानिभ्यश्चवो नमो नमः नमस्तक्षभ्यो रथकारेभ्यश्चवो नमो नमः कुलाले कर्मारेभ्यश्चवो नमो नमः पुञ्जिष्टेभ्यो निषादेश्चवो नमो नम किशुकृद्भ्यो धन्वकृद्भ्यश्चवो नमो नमो फनिभ्यश्चवो नमो नमश्वभ्यश्वपदिभ्यश्चवो नमः नमो भवारि च रुद्रारि च नमः शर्वारि च पशुपतने च नमो ग्रीवारि च श्रीकण्ठारि च नमः कवर्दिने च व्युक्तये च नमः सहस्राक्षारि च चतुर्धङ्गने गिरिशारि च शिविष्टारि च नमो मीढष्टमारि च नमो ह्रस्वारि च वामनारि च नमो बृहते च वर्णीरसे च नमो वृद्धारि च नमो अग्रिरारि च प्रथमारि च नमः आशवे चादिरारि च नमः शीघ्रिरारि च नम ऊर्म्यारि च वस्वन्यारि च नमः स्रोजस्यारिद्वीप्यारिद नमो ज्येष्ठारिद कनिष्ठारिद नमः पूर्वदारिद च नमो मध्यमारिद अपगल्भारिद नमो निघन्यारिद च नमः सोभ्यारिद प्रतिसर्यारिद नमो पूर्वर्यारिद खल्यारिद नमः श्लोक्यारिद अवसान्यारिद नमो वन्यारिद नमः श्रवारिद प्रतिश्रवारिद नमः आशुषेणारिद च नमः शूरारिद अपभिन्नदे च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च च नमः सुदारिद शुनसेनारिद नमो दन्दभ्यारिद हनन्यारिद नमो धृष्टवेद नमो दूतारिद प्रहिदारिद नमो तीक्ष्णेषवे चादुधिने च नमः स्वादुधारिद सुधन्वने च नमः श्रुत्यारिद च नमः काट्यारिद नीप्यारिद नमः सूद्यारिद सरस्यारिद नमो नाद्यारिद च नमः कोप्यारिद वट्यारिद नमो वर्ष्यारिद वर्ष्यारिद नमो मेघ्यारिद च नम ईर्धकारिद दप्यारिड नमो वात्यारिड रेश्मिरारिड नमो वास्त्य च वास्त्वपारिद नमः सोमारि च रुद्रारिड नमस्ताम्रारि दारुणारिड कारि च पशुपतरे च नम उग्रारि च भीमारिड नमो अग्रे भूरे वधारिड नमो हन्त्रे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्कारारिड शम्भवे च मयोभवे च नमः शङ्करारिड मरस्करारिड नमः शिवारि च शिवतर तीर्थारिड गोल्यारिड नमः पार्यारिड प्रतरणारि चोत्तरणारिड नम आचार्यारिड लाद्यारिड नमः शिष्प्यारिड ज्ञारिड नमस्य गत्यारिड प्रभाक्यारिड नम इरिण्यारिड प्रवच्छारिड नमः किगुंशिलारिड खगणारिड नमः कवर्दिने च नमो गोष्ठ्यारिड गृह्यारिड नमस्तल्प्यारिड च नमः काट्यारिड गह्वरेष्ठारिड नमो हृदयारिड
ప్యారమఃపాగం సవ్యారడ స్యారడ నమశుష్ట్యారడ చనమాలప్యారర్ణ్యారర్ణ్యారడ నమోపగరమాణ నమ ఆఖిరేజ ప్రఖిరేజ నమోవక్కిరిగేభ్యో దేవానాగం నమో విక్షీణగేభ్యో నమో విజిన్వత్కేభ్యో నమ ఆనిర్హతేభ్యో నమ ఆమీవత్కేభ్యే అంధసస్పదే దరిద్రం నీలలోహిత ఏషాం పురుషాణామేషాం పశూనాం మా రోమో ఏషాం కించన మమత్ యాతే రుద్రశివాతనో శివ విశ్వాహ భేషది శివా రుద్రస్య భేషది ఇమాకుం రుద్రాగ తపసే కవర్దినే క్షజద్వీరాజ ప్రభరామహే మతిం యథా నశ్యమసద్విపదే చతుష్పదే రామే అస్మిన్ననాదురం మృడానో రుద్రోదనో మదస్కృతి క్షజద్వీరాజ నమసా విధేమతే గచ్చంచుద్ర ప్రణీత మానో మహాంగముత మానో అర్భగం మానవక్షంత ముత మానవ మానవధీ పితరం మోద మాతరం ప్రజామాన మానస్తోకేతన మాన ఆరుషి మానో గోషు మానో అశ్వేశురీరుష వీరాన్ మానో రుద్రభావితోపధీర నమసా విధేమతే ఆరాత్తే గోభ్రమదపూర్షగ్నేక్షగద్వీరాజ స్మేదే అస్తు రక్షాదన అధిజదేవ ప్రోక్షాదన స్తుతంగత్తసదైజవానం భీమముపహత్తముగ్రం రాజరిత్రే రుద్రస్తవానో అన్యంతే అస్మన్నిపవంతు సేనా ఆహ పరిణో రుద్రస్య హేతు వృణక్త పరిత్వేషస్య దుర్మతిరఘాయో నమస్తే అస్తు భగవ యాస్తే సహస్రగం హేటమస్పన్నిపబంధు సహస్రాణి సహస్రధా సహస్రశోరే రుద్రాధిభూమ్యాం సహస్రయోజనే వధన్వాని జన్మసి అస్మిన్మహత్కర్ణవేంతరిక్షే భవా అధి నీలగ్రీవా శ్రీకంఠాదిపగం రుద్రా ఉపశ్రిదా ఏ వృక్షేషు సస్పింజరే భూతానామధిపతదో విశిఖాసః కవర్దిన ఏ అమ్నేషు వివిధ్యం దిపాత్రేషు విపదో జనాన్ ఏ పథాం ప్రతిరక్ష ఐల వృదారవ్యుధ ఏ తీర్థాని ప్రజలంది సుకావంతో నిషంగిణ ఏతావంతశ్చ భూయాశో రుద్రావిదస్థిరే ఏషాకుం సహస్రయో జనే వధన్వాని జన్మసై నమో రుద్రేభ్యో రే పృథివ్యాయ ఏంతరిక్షే దివి పాతో వర్షమిషమస్తేభ్యో దృశ ప్రాచీర్దృశ దక్షిణ నమస్తే నో మృడయంతు దేజం విష్మోదశ్చ నో ద్వే జంభే దధామీ త్ర్యంబకై దామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోర్ముక్షీరమామృతాత్ యో రుద్రో అగ్నౌ యో అప్సుజ ఓషధీషు యో రుద్రో విశ్వ ఉపేషదస్మై రుద్రాజ నమో అస్తు తమష్టహిరస్విషస్సుజన్ వాజో విశ్వస్య యక్ష్వామహేసౌ మనసాజ రుద్రం నమోభిర్సురందువస్య అయం మే విశ్వభేషోజంభిమర్షన ఏతే సహస్రమితం వాషా మృత్యోమర్త్యాహంతవే తాని యజ్ఞస్య మానజా సర్వానవరిరామహే మృత్యవే స్వాహ ఓం నమో భగవతే రుద్రాజ విష్ణవే మృత్యుర్మే పాహి సదాశివో అజ్ఞా విష్ణు సజోషసే మా వర్ధంతు వాంగిర జుమ్నైర్వాదేభిరాగతం వాజష్టమే ప్రసవష్టమే ప్రగతిష్టమే ప్రసిదిష్టమే ఋతుష్టమే స్వరష్టమే శోకష్టమే శ్రావష్టమే జ్యోతిష్టమే శుభష్టమే ప్రాణష్టమే బాణష్టమే వ్యానష్టమే సుష్టమే ఆధీనంచమే వాక్చమే మనష్టమే చక్షుష్టమే శ్రోత్రంచమే దక్షష్టమే బలంచమ ఓజష్టమే సహస్ ఆదిష్టమే దదాచమ ఆత్మాచమే ఆత్మచమే.
चतुर्विगुं षदिष्टमे अष्टाविगुं षदिष्टमे द्वात्रिगुं षट्समे षट्त्रिगुं षट्समे त्रिगुं षट्समे चतुश्चत्वारिगुं षट्समे अष्टाचत्वारिगुं षट्समे वादश्च प्रसवश्च विदश्च धादव्यष्टिरश्चान्त्यादनश्चान्त्यश्च भुवनश्चाधिपतिश्च इडा देवहोर्मनुर्यज्ञनिर्बृहस्पतिरुत्थापदानि विश्वे देवास्सो ओक्तवादः पृथिवीमातर्मा माहिगुंसैर्मधुमनिश्च मधुवक्ष्यामि मधुवदिष्यामि मधुमति भवाचमुद्यासुकं शुश्रूषेण्याम् मनुष्येभ्यस्तं मान्तु शोभानि पितरो न वदन्तो ॐ शान्ति सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद स्वभाविं विश्वतो वृत्वा अत्यधिष्ठद्दशाङ्गुलं पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यं पुरामृतत्वस्येषा नः हिरण्येनातिरोहति एतावानस्य महिमा अतोऽध्याजागुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वोदयः पुरुषः पादोऽस्येह भवत् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराटचारिता विराजो अधिपूरुषः सुजातो अत्यरिष्यत पश्चाद्भो यत्पुरुषेण हविषा देवादिज्ञमतन्वदा वसन्तो अस्यासीदाज्यं ग्रीष्मदिद्भः शरद्धभिः सप्तास्यासन् परिधरः त्रिः सप्त समिधः कृताः देवादद्यज्ञं तन्वानाः अबध्यन् पुरुषं वशं तैरज्ञं बर्हिणि प्रोक्षन् पुरुषं जातमग्रदः तेन देवा अगजन्ता साध्यार्षदश्चरे अस्माद्यज्ञाच्छर्वहुतः संभृतं बृहदाज्यं कुशोगस्तागश्चक्रे वानव्यान् अरण्यान् ग्राम्याश्रये तस्माद्यज्ञाच्छर्वहुतः कृतः सामानयज्ञिरे छन्दागुंसिरज्ञिरे तस्मात् यजस्तस्मादजारद तस्मादश्वा अजायन्त एके चो भजानदः गावो हरज्ञिरे तस्मात् तस्माज्जाता अजावजः यत्पुरुषं व्यदधुः व्यकल्पयन् मुखं किमस्य गौ बाहु कावोरूपादावुच्येते ब्राह्मणास्य मुखमासीद बाहुरारण्यः कृतः भूरोगदस्यद्वैष्यः मध्यागुं शूद्रो अजानत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजानत मुखादिन्द्रश्चाग्निश्च प्राणाद्वाजुरजानत नाभ्या आसीदन्तरिक्षं शीर्ष्णाद्यौ समवर्तत मध्याम् भूमिर्दिश श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेदम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा भिवदनिगतास्ते भ्राता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिषश्चतस्रः तमेवम् विद्वानमृतरिह भवति नान्यः पन्था अजनान विद्यते यज्ञेन यज्ञमगजन्तदेवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्य सन्ति देवाः अभ्यः सम्भोधः पृथिञ्जैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमादानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतरिह भवति नान्यः पन्था विद्युते जनाज प्रजापतिश्चरदिगर्भे अन्तः अजायमानो बहुधा विजानते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्यादपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः अमरुचार्य ब्राह्मणे ऋषं ब्राह्मं जरजन्तः देवा अग्रे तदब्रुवन् यस्मैवं ब्राह्मणो विद्यात् तस्य देवा असन्वषे श्रेष्ठदे लक्ष्मीश्च पत्न्यौ अहोरात्रे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमं मनिषाणा सर्वं मनिषाणा
Kachayo Ravrani Mahe, Radhi Dignada, Radhi Dignavadade, Devi is Sustirastanaha, Suster Manushepya, Urdhanjika to Petadam, Sanna Astud Vivade, Sanjadushpade, Om Shanti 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 Sahasrati Hunakto Sahavir Yangara Babahe Sapta ime lokare sujaram de prana sapta sapta adas samudra giradas to sarves ma chandam de sindhavas varuba adas tavishva oshadhadorasa godastish tatyandaratma brahma devana ambadave kavina mrishar viprana Pragana am Shedo Grudrana Gaspatitra Vanana Gum Pavitramate Terevana Ajame Kan Lohida Shukla Krishnam Bakhvim Pradan Jadadam Tigum Sarobam Ajoke Kodushamano Nushete Jahatje Bhukta Bhoga Majo Onyaha Agam Sashudishad Vasurandarik Shasar Kave Dishadati Cherduro Nasad Rishadva rasadra dasadvyo masadabja gojar daja rijar dam brahat dam mikshre namasya yogir bhadesh bhadamo vasya dhama anushvadhama vahama dadas vasvaha gradam prashabhavakshi havya nirmadhumagum udaradupagum suna samamradatva manat bhradasya nama guhkinga dastidih devada mamradasya nabhi Vajanna maprabrava magrite naspinidik dharajama namo bhihi Upa brahma shrunavachasyaman chudushringovami dauraretat Chatvari shringatrido asyapada Shirshe rakta hastako asya Tridhavadhyo vrishaboro raviti maho devo martyagum avivesha Tridhahidam panibhir guhyaman Vaso ghritaman vavindan Indra deka gum sorya ekan jadana vena deka gasvadhaja nishta daksha Yo devana ambrasamam purasta Vishvadhyo rudra maharishi Hiranya garbham vasya dajajamana gum sano devas Smritya sayyunakto Esmat paranna paramasti kinchidya Nani do nadhyayo Vrikshadi vastabdha divideshthatte gaste nedam purnam purusheda sarvam Na karmana na prajaja Vuhajam vibhrajate tadyadado vishanti Vedanta vijnana sunishchitadha sanyasayoga Didada shuddha sattva E brahma loke dupara antakale paravrata parimukshanti sarve Dakram vipapam parame eshpubhu nayat pundarikam Pura madhya saggastham tatravira Dakram gaganam kishokas kaspirya dantas tatupasitabhyam Yome dato swarapvokto vedam Teda pratishthitaha Tasya prakritili nasya dasparasya maheshwaraha Sahasrathiraham devam vishvaksham vishvashambhavam Vishvannarajanam devabaksharam paravam padam Vishvadav paravan nityam Vishvannarajanakum harim Vishvavevedam purushastad Vishvamupadivade Padim Vishvasyatmeshwaragum Shivamachyudam Narajanam mahagnedam Vishvatmanam parayanam Narajanam parajyodiratma Narajanam paraha Narajanam param brahmanam Narajanam paraha Narajanam parajyodiratma Dhyanam Narajanam paraha Itchakinjijjagacharvandrishyade shrojade viva Andarvahishtadacharvam vyapyanarajanasthidaha Anantamavyajan kavikum samudrendam vishvashambhuvam Padmakoshapradikashakum hridanchapyadhomukham Adhanishtyavidasyantenabhyamuparidishthati Valamala kumbhati vishvasyayatanam mahat Sandadakum shilabhistulam vatyakoshasannibham
तस्यान्ते सुषिरगं सूक्ष्मन्दस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः सोग्रभक्तृभजं तिष्ठन्नाहारमजरः कविः त्रियगूर्ध्वमधः शालीरश्वजस्तस्य सन्दधा सन्दापयति स्वन्देहमापाददलमस्तकः तस्य मध्ये वह्निशिखा नीरोऽध्वा व्यवस्थितः नीलदोरिदमध्यस्थालेखे बभास्वरा निवारशोकवर्तं दीपीदाभास्यणोपमा तस्या शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिश्च ह्रस्वोऽक्षरः परमस्वराड् आदित्यो वा एष एतन्मण्डलं तपदिदत्रतारजस्तदृचामण्डलगुं सरज लोकोच्छजदेशदेतस्मिन्मण्डलेऽर्चिर्दीप्यदेतानि सामानि ससाम्ना लोकोच्छजदेश एतस्मिन्मण्डलेऽर्चिषि पुरुषस्थानि सगजुषा मण्डलगुं सगजुषान् लोकस्यैषा त्रैरेव विद्या तपदि सोऽन्तरादित्ये हिरण्मजः पुरुषः श्रोत्रमात्मा मनोमन्यर्मनुर्मृत्युः सत्यमित्रो वाजुर प्राणो लोकपालः कः किं गण्डच्छत्यमन्नमृतो जीवो कथमस्वयम्भु ब्रह्मैतदमृतदेश पुरुष एष भो नामधिपतिर्ब्रह्मणस्यायुज्यगुंसलोकतामाप्नोत्येतासामेव देवता नागुं सायुज्यगुं सार्ष्टिदागुं समानलोकतामा त्रिज एवं वेदेत्युपनिषत् निधनपतये नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः स्वलिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सौर्यस्य सर्वलिङ्गस्थापयति पाणिमन्त्रं पवित्रं सद्यो जातं प्रपद्यापि सद्यो जाताय वै नमो नमः भवे भवे नाति भवे भव स्वमा भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो करणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः घोरेभ्योऽथ घोरेभ्यो घोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतदेऽम्बिकापतद उमापतदे पशुपतदे नमो नमः मृतगुं सत्यं परं ब्रह्म पुरुषं द्रष्टपिङ्गलम् ऊर्ध्वरेदं विरूपाक्षं विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रस्तन्महो नमो नमः विश्वं भूतं भुवनं चित्रं बहुधा जातं जायमानं च यत् सर्वो केश रुद्रस्तस्मै रुद्राय नमो अस्तु तद्रुद्राय प्रतेदसे मेघष्टमाय दव्यसे वाचे वसन्तभगुं हृदे सर्वाक्येष रुद्रस्तस्मै रुद्राय नमो अस्तु यस्य वैकङ्गत्यग्निहोत्र हवणि भवति प्रत्येव साहुदयस्तिष्ठन्त्यथो प्रतिष्ठित्यै सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः
Abhergirbhargajato na unamapyajajaharivo vardhamanaha Yadastotrabhyo mahigotra ruja bhoreshthabhajo adhatesyama Brahma prava vishmadanno mahasid Om shanti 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 Hare Om Kahaviryankaravavahai Tejasinavadhitamastu mavitrishavahai Om shanti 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 Abhidha apno diparam Tadesha bhukta Satyam jnanamanantam brahma Yoveda nihitam guhayam Paramevyo man So ashnute sarvan kama anchaha Brahmana vipaschite dir Tasmadva etasmadatmana akashasambhutaha Akashadvayuhu vayoradnihi agnerapaha Ajyaprathivi hivya oshadayaha oshadhityonnam Annat purushaha Sava esha purusho narasamayaha Tasyedame vashiraha Ayam dakshinaf pakshaha Ayam uttaraf pakshaha Ayam atmaha Yam buddham pravesha Kadapyesha shloko bhavati Annadvai prajaf prajayante Kastya prithivi kishritaha Atho anne naiva jivanti Athaina dapi anyantataha Annagumhi bhutanan jeshtham Asmaat sarvaushadamuchyate Sarvam vaitennamapnuvanti Ennam brahmopasate Annagumhi bhutanan jeshtham Tasmaat sarvaushadamuchyate Annaat bhutani jayante Yatanyanena vardhante Adyate kicha bhutani Tasmaat annantaduchyata iti Tasmaat vahe tasmaat annara samayate Anyantara atma pranamayaha Enaisha purnaha Sava esha purusha vidha eva Asya purusha vidhata Anvayam purusha vidha Tasya prana eva shiraha Yano dakshinaf pakshaha Savana uttaraf pakshaha Akasha atma Jivi buddham pratishtha Tadapyesha shloko bhavati Pranam deva anu pranam te Manushya avasavasaye Prano hi bhuta namayuho Asmaat sarvayusha muchyate Sarvamevata ayuriyante Ye pranam brahmopasate Prano hi bhuta namayuho Asmaat sarvayusha muchyata iti Asyaisha eva sharira atma Yafpurvasya Asmaat va etasmaat pranamayat Anyantara atma manomayaha
ब्रह्मणः सवा एष पुरुषविध एव तस्य पुरुषविधः अन्वयं पुरुषविधः तस्य यजुरेव शिरः ऋग्दक्षिणः पक्षः सामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो विवर्तन्ते अप्राप्यमनसा सह आनन्दं ब्रह्मणो विद्वान् विभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधता अन्वयं पुरुषविधः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा महः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानै यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्म ज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्देव तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्माद्विज्ञानमयात् अन्योन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविध एव तस्य पुरुषविधवान्वयं पुरुषविधः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मबुद्धं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेत् वेद सन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातो न प्रश्नाः उता विद्वानमं लोकं प्रेत्य कश्चन गच्छति आहो विद्वानमं लोकं प्रेत्य कश्चित् समश्नुता लोकामयता बहुस्यां प्रजायेयेति सतपोतप्यता सतपत्सत्त्वा इदं सर्वमसृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सत्यत्यच्चाभवत् निरुक्तं च निरुक्तं च निलयनं च निलयनं च विज्ञानं च विज्ञानं च सत्यं चामृतं च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्यागच्छते तदप्येष श्लोको भवति ीषास्मात् तदात्मानज्ञ स्वयमकुरुत कस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतम्
रसो मैसः रसज्ञस्येवायं लब्ध्वानन्दे भवति कोष्येवान्यात्कः प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष ह्येवानन्दयाति यदाज्ञे वैष एतस्मिन्नदृश्येनाज्ञे निरुक्ते निनयन् भयं प्रतिष्ठां विन्दते अथ सो भयङ्गतो भवति यदा ह्ये वैष एतस्मिन्नुदरमन्तरं अथ तस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति भीषास्माद्वादः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावपि पञ्चम इति सैषानन्दस्य मीमांसा भवति युवा स्यात् साधु युवाध्यायकः आदिष्ठो दृढिष्ठो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् एको मानुष आनन्दः केये शतं मानुषा आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य चागामहतस्य केये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य चागामहतस्य ये शतं देवगन्धर्वाणामानन्दाः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य चागामः तस्य ये शतं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानां देवानामानन्दः श्रोत्रियस्य चागामः तस्य ये शतमाजानजानान् देवानामानन्दाः एकः कर्म देवानां देवानामानन्दः ये कर्मणा देवानपि यन्ते श्रोत्रियस्य जागामः तस्य ये शतं कर्म देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य चागामः तस्य ये शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य चागामः तस्य ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य चागामः तस्य ये शतं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः श्रोत्रियस्य जागामः तस्य ये शतं प्रजापतेरानन्दाः स एको ब्रह्मण आनन्दः श्रोत्रियस्य जागामः तस्य पुरुषे यस्यासावादित्ये सलेकः स एवं वित् अस्माल्लोकाभ्येत्य एकमन्नमय आत्मानमुपसङ्ग्रामति एतं प्राणमयमात्मानमुपसङ्ग्रामति एतं मनोमयमात्मानमुपसङ्ग्रामति एतं विज्ञानमयमात्मानमुपसङ्ग्रामति एतमानन्दमयमात्मानमुपसङ्ग्रामति तदङ्गो भवति यतो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च भेदे एतं हवावनतपदे किमहं साधुना करवम्
किमहं पापमकरवमिति सयमेवं विद्वामे ते आत्मा शुद्धस्पृणुते भूहेक्ये वैष एते आत्मानज्ञस्पृणुते सयमेवं मेरा मुन्नूर इलि मुन्नूर सहनाभवतो सहनो भुनक्तो सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः Thank you.
Thank you.
विषय